अथ श्री गणपत्यर्थर्वशीर्ष प्रारंभ श्री गणेशाय नमः। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिररङ्गैस्तुष्टुवासंस्तनूभिः वेशेम देवहितमेदायु। ओम स्वस्ति न इन्द्रो रुद्रश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। अथ श्री गणेशाथर्वशीर्ष व्याख्यास्याम। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वमाम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवोत्तरत्तात् अवदक्षिणात्तात् अवचोर्धात्तात् अवधरात्तात् सर्वतो मा पाहि पाहि समन्तात्। त्वं वाङ्मयस्सं चिन्मय त्वमानन्दमयस्सं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिततत्त्वो जायते सर्वजगदिततत्त्वसिष्ठति सर्वजगदितत्त्वयि लयमेष्यति सर्वजगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभ त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकं त्वा योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं गणादिपूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतल अर्धेन्दुलसितं तारेण रुद्धम् एतत्तत्त्वमनुस्वरूपं गकारपूर्वरूपम् अकारमध्यं रूपम् अनुस्वारच्छान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धि सैषा गणेशविद्या गणकऋषि निश्रुत गायत्रीच्छन्द गणपतिर्देवता। ओम गं गणपतये नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तचतुर्हस्तं पाशमं कुशधारिणं रदं चं वरदं हस्तैर्बिभ्राणामशकध्वजं रक्तं लम्बोदरं शुभकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणं मुच्यतम् आविर्भूतं च सृष्टायदौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनावरा। नमो रात्पते नमो गणपतये नमो प्रथमपतये नमस्तेस्तु लंबोदराय कदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशीर्षयोदिते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वथा सुखमेधते स पच्यमहापापात् प्रमुच्यते। सायं धियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुज्यानो अपापो भवति सर्वत्र धियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशिष्याय न देयं यो यदि मोहाद्दासति स पापीया न भवति सहस्रवर्तनात् यमें कामं धीते तमनेन साधयेत। अनेन गणपतिं भीषिञ्चति स वाग्मी भवति चतुर्थ्या मनश्रन जप्ति स विद्यावान् भवति। इत्तथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति। यो दुर्वाङ्कुरैर्यजति स वैश्वानरपौमो भवति यो लाजैर्यजति स यशुवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलं वाप्नोति यः साध्यसमिद्भिर्यजति स सर्वलभते स सर्वलभते। अष्टौ ब्राह्मणां सम्यग् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्या प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वइदं भवति स सर्वइदं भवति एवं वेद इत्युपनिषदम्। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः
स्थिररङ्गैस्तुष्टु वासस्तनूभिः वेशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो रुद्रश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। इति श्रीगणपत्यत्थर्वशीर्षे समाप्तम्।